नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अन्ताराष्ट्र बहिराकाशनिलये प्रथम भारतीय यात्रिकः इति ख्यातिः शुभांशुक्लमहोदयं गच्छति। 4 आक्सियं वाहनम् अमेरिका राष्ट्रस्य फ्लोरिडा शून्याकाशनगरस्थानात् केन्नेडी स्पेस् सङ्केतात् जून मासस्य 8 दिने व्योमपथं सञ्चरेत्। आक्सियं 4 दौत्यसङ्घस्य पैलट् चालकः भवति शुभांशुशुक्ला महोदयः अभिनन्दनानि आशंसे। अन्ताराष्ट्रविमानसङ्घैः साकं प्रवर्तितुं भारतराष्ट्रस्य बृहत्तमविमानसङ्घः इण्डिगो पद्धतिम् आविष्करोति। डेल्टा एर्लैन्स्, एर् फ्रांस, विर्जिन अटलांटिक प्रभृतिभिः विमानसङ्घैः साकमेव हस्ताक्षरम् अकरोत्। यूरोपियन राष्ट्रेषु उत्तर अमेरिका राष्ट्रेषु च व्योमयानबन्धस्य संवर्धनमेव लक्ष्यं भवति। धन्यवादः।